जो शांतिनाथ भगवान की जय। जो परम पूज्य गुरुदेव आचार्य श्रीमद सागर जी महाराज की जय। ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ओम नमो हरते भगवते श्रीमते श्रीमत्पार्थिसंग्रहाय द्वादश गण परिवेष्टिताय शुक्ल ध्यान पवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मे परम सुखाय अनंत संसार चक्रनाय अनंत ज्ञानाय अनंत रत्नाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय त्रिलोक शंकराय सत्य ज्ञानाय सत्य सम्मने धरणेन्द्र फणा मंडल मंडिताय उपचार विनाशनाय घाति कर्म क्षय कराय अजराय अमराय अस्माकं राजस्थान प्रांते जयपुर नगरे नांगल्या ग्रामे देवाय देव शांतिनाथ चैत्यालय मध्ये मासोत्तम मासे चैत्र मासे शुक्ल पक्षे चतुर्दशी दिने शुक्रवार से पौर्वाणिका समय मुनि आर्यका श्रावक श्राविका चतुर्थी संघस्य श्री दीपक जी सुपुत्र तुषार जी आशीष जी गर्ग गर्ग स परिवारस्य मुरादाबाद मृत्युं हन्तुकामं रतिकामं बलिकामं क्रोधं पापं वेदं वायुधानं सरशत्रं सर्भयं सराजभयं सचोरभयं सदुष्टभयं यो सर्पभयं सरवृष्टिभयं सरग्रहभयं सरदोषं सरव्याधिं सरक्षामडाम्रं सरपरमन्त्रं सरात्मघातं सरपरघातं सरकुक्षिरोगं सरशूलरोगं सरक्षयरोगं सरक्षिरोगं सरशिरोरोगं सरजर्रोगं सरनरमारीं सरगजमारीं सरअश्वमारीं सरगोमारीं सरमहिष्मारीं सरअजमारीं सरसस्यमारीं सरधान्यमारीं सरवृक्षमारीं सरगुल्मारीं सरलतामारीं सरपत्रमारीं सरपुष्पमारीं सरफलमारीं सरराष्ट्रमारीं सरदेशमारीं सरविस्मारीं सरकुरोहिताग्नि डाग्निभयं सरवेदनीयं सरमोहनीयं सर्वापसमारं सरदुर्भगं। ओम सुदर्शन महाराज चक्र विक्रम तेजोबल शौर्यवीर वंशम शांति सर्जनानंदम सर्जीवानंदम सर्राजानंदम सर्भव्यानंदम सर्गोकुलानंदम सरग्राम नगर खेट करवट मट्टन पत्तन द्रोणमुख जनानंदम सर्वलोकानंदम सर्वदेशानंदम सरसत्वंशम सर्वानंदम। राजस्थान प्रांते जयपुर नगरे नांगल्या ग्रामे देवाय देव शांतिनाथ चैत्यालय मध्ये मुनि आर्यका श्रावक श्राविका चतुर्थी संघस्य श्री दीपक जी सुपुत्र सुतार जी आशीष जी गर्ग गर्ग स्वपरिवारस्य सरपाप सरदुःख हन हन दह दह पच पच पाचे पाचे कुट कुट शीघ्र शीघ्र वद्मा रूम रूम फट स्वाहा। यस्तु दिशु लोकेषु व्याधिवस्तं भरितम् अभयं क्षेमारोग्यं स्वस्थिरस्तो विधीयते। कल्याणमस्तु कमलाभिमुखी सदास्तु दीर्घायुरस्तु कुलगो समधिरस्तु आरोग्यमस्तु वितार्थफलाप्तिरस्तु भद्रं तवास्तु जिनपुङ्ग भक्तिरस्तु। ओम नमो हरते भगवते श्रीमते रक्षणासे दोषाय दिव्य तेजो मूर्ते नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न विनाशनाय सर्वपापनाशनाय सर्वरोगोपद्रविनाशनाय सर्वपर्कक्षुद्रोपद्रविनाशनाय सर्वक्षाम डामरनाशनाय ओम ह्रां ह्रीं ह्रूं ह्रौं ह्र अस्यासा नमः। राजस्थान प्रांते जयपुर नगरे नांगल्या ग्रामे देवाय देव शांतिनाथ चैत्यालय मध्ये संपूर्ण विश्व में महामारी रोग शांत्यर्थम। आरोग्य लाभं करो करो, सर्वशांतिं करो करो, सर्वपुष्टिं करो करो, सर्वतुष्टिं करो करो। ह्रूं फट् स्वाहा। सम्पूजिकानां प्रतिपालकानां यतीन्द्र सामां तपोधनानां देशस्थराष्ट्रस्य पुरुषराज्ञां करोतु शान्तिं भगवान् जिनेन्द्र, करोतु शान्तिं भगवान् जिनेन्द्र। जो शांतिनाथ भगवान की, जो चौबीसों भगवान की जय, जो परम पूज्य गुरुदेव आचार्य श्री 108 विमल सागर जी महाराज की। और गंगमती माता जी की जय।